गोष्पदी कृतवाराशिम गोष्पदी कृतवाराशिम गोष्पदी कृतव गोष्वदी गोष्वदी कृतवाराशिम हेलो आई एम नॉट एबल टू हियर यू गोष्पदी कृतवाराशिम गोष्पदी कृतवाराशिम गोष्पदी कृतवाराशिम मशकी कृतराक्षसम मशकी कृतराक्षसम मशकी कृतराक्षसम रामायण महामाला रामायण महामाला रत्नम वंदे नीलात्मजम रत्नम वंदे नीलात्मजम रत्नम वंदे नीलात्मजम गोष्पदी कृतवाराशिम मशकी कृतन राक्षसम रामायण महामाला रत्नम वंदे नीलात्मजम गोष्पदी कृतवाराशिम मशाकी क्रि मशाकी कृतराक्षसम रामायण महामाला रत्नम वंदे नीलात्मजम गोष्पदी कृतवाराशिम मशाकी क्रि ओके इदानीं एवरीवन कैन लिसन टू मी राइट इदानीं श्रूयते खलु फॉर एवरीवन श्रूयते अस्तु अस्तु सीतारमण महोदय मनोजवम एकनिमिषम् अञ्जनानन्दनम् वीरम् अञ्जनानन्दनम् वीरम् अञ्जनानन्दनम् वीरम् जानकी शोकनाशनम् जानकी शोकनाशनम् जानकी शोकनाशनम् कपीशमक्षहन्तारम् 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 वन्दे लङ्काभयङ्करम् वन्दे लङ्काभयङ्करम् वन्दे लङ्काभयङ्करम् अञ्जनानन्दनम् वीरम् जानकी शोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् अञ्जनानन्दनम् वीरम् जानकी शोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् आम् उत्तमम् साई कुलकर्णी भगिनी मनोजवम् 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 मारुततुल्यवेगम् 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 जितेन्द्रियम् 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 बुद्धिमतां वरिष्ठम् बुद्धिमतां वरिष्ठम् बुद्धिमतां वरिष्ठम् वातात्मजम्
वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि Janani, please, one request is there. Please allow me to recite next shloka also, because I'm trying since morning to join the meeting and recite. Bhagini, please raise your hand. I will call your name surely. Okay. For next shloka also, may I? Okay, fine. Bhagini. मनोजवं मारुततुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि मनोजवं मारुततुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि यू कैन रेज योर हैंड आई विल श्योरली कॉल यू ओके प्रिया भगिनी उल्लंघ्य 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 सिंधो सलिलम सलिलम सिंधो सलिलम सलिलम फर्स्ट हियर भगिनी सलिलम देन सलिलम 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 यशोकवह्निम् यशोकवह्निम् जनकात्मजायाः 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 आदायत्तेनैव आदायत्तेनैव ददाहलङ्कां नमामितम् नमामितम् प्राञ्जलिराञ्जनेयम् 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 उल्लङ्घ्य सिन्धोः सलिलं सलिलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाहलङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् उल्लङ्घ्य सिन्धोः सलिलं सलिलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाहलङ्कां नमामितं प्राञ्जलिराञ्जये जनेयम् आम् उत्तमम् एकनिमिषम् अस्तु नीतिगुप्ता भगिनि आञ्जनेयमति आम् सारि It just got hanged. Anjaneyamati patalam patalananam
आंजनेयमतिपाटलाननम कांचनाद्रि कमनीय विग्रहम पारिजात तरुमूलवासिनम भावयामि पवमाननंदनम आंजनेयमतिपाटलाननम कांचनाद्रिकमनीयविग्रहम पारिजाततरुमूलवासिनम भावयामि पवमाननंदनम आंजनेयमतिपाटलाननम कांचनाद्रिकमनीयविग्रहम पारिजाततरुमूलवासिनम भावयामि पवमाननंदनम उत्तमम् धन्यवाद श्री उमालक्ष्मी भगिनी यत्र यत्र रघुनाथ कीर्तनम् यत्र यत्र रघुनाथ कीर्तनम् यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् तत्र तत्र कृतमस्तकांजलिम् तत्र तत्र कृतमस्तकांजलिम् बाष्पवारि परिपूर्णलोचनम् बाष्पवारि परिपूर्णलोचनम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मारुतिं नमत राक्षसान्तकम् मारुतिं नमत राक्षसान्तकम् यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् बाष्पवारि उत्तमं भगिनि सुजाता देशमुख भगिनी वेद वेद्ये परे पुंसि वेद वेद्ये परे पुंसि वेद वेद्ये परे पुंसि जाते दशरथात्मजे जाते दशरथात्मजे जाते दशरथात्मजे वेद प्राचेत सादासीत् वेद प्राचेत सादासीत् वेद प्राचेत सादासीत् साक्षात् रामायणात्मना साक्षात् रामायणात्मना
साक्षात् रामायणात्मना वेद वेद्ये परे पुंसि जाते दशरथात्मजे वेद प्राचेत सादासीत् साक्षात् रामायणात्मना वेदे वेद्ये परे पुंसि जाते दशरथात्मजे वेद प्राचेत सादासीत् साक्षात् रामायणात्मना उत्तमं धन्यवाद स्वागतम् ए वि जयश्री भगिनी चरितं रघुनाथस्य चरितं रघुनाथस्य चरितं रघुनाथस्य शतकोटिप्रविस्तरम् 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 एकैकमक्षरम् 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 प्रोक्तम् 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 महापातकनाशनम् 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 चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम् उत्तमं भगिनि साई कुलकर्णी भगिनि शृण्वन् रामायणं भक्त्या शृण्वन् रामायणं भक्त्या शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा यः पादं पदमेव वा यः पादं पदमेव वा स याति ब्रह्मणस्थानम् स याति ब्रह्मणस्थानम् स याति ब्रह्मणस्थानम् ब्रह्मणा पूज्यते सदा ब्रह्मणा पूज्यते सदा ब्रह्मणा पूज्यते सदा शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा आं भगिनि ब्रह्मणस्थानं देन् ब्रह्मण स याति ब्रह्मणस्थानम् इट् इस् नाट् ब्रह्म इट् इस् ब्रह्मणस्थानं स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा उत्तमं श्लोक वाल्मीकिगिरिसम्भूतम् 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 रामसागरगामिनी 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 पुनाति भुवनं पुण्या पुनाति भुवनं पुण्या पुनाति भुवनं पुण्या रामायण महानदी रामायण महानदी रामायण महानदी
वाल्मीकि गिरि सम्भूतं रामसागर गामिनी पुनाति भुवनं पुण्या रामायण महानदी। वाल्मीकि गिरि सम्भूतं रामसागर गामिनी पुनाति भुवनं पुण्या रामायण महानदी। सम्भूता सम्भूता आम् उत्तमम्। सीतारामन् महोदय श्लोकसारसमाकीर्णम्। श्लोकसारसमाकीर्णम् श्लोकसारसमाकीर्णम् सर्गकल्लोल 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 संकुलम् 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 काण्डग्राहमहामीनम् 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 वन्दे रामायणार्णवम् वन्दे रामायणार्णवम् वन्दे रामायणार्णवम् श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम्। श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम्। आम् उत्तमम्। प्रमोद् महोदय यः कर्णाञ्जलि प्रमोद् महोदय यः कर्णाञ्जलि यः कर्णाञ्जलि यः कर्णाञ्जलि सम्पूटैरहरः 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 सत्पुरुषहरस्वामहोदय सम्पूटैरहरः सम्पूटैरहरः सम्यक् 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 पिबत्यादरात् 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 यः कर्णाञ्जलि सम्पुटैरहरः सम्यक् पिबत्यादरात् यः कर्णाञ्जलि सम्पुटैरहरः सम्यक् पिबत्यादरात् यः कर्णाञ्जलि सम्पुटैरहरः सम्यक् पिबत्यादरात् सम्यक् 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 वाल्मीकेर्वदनारविन्द वाल्मीके वाल्मीकेर्वदनारविन्द वाल्मीकेर्वदनारविन्द गलितं गलितं रामायणाख्यं मधु रामायणाख्यं मधु रामायणाख्यं मधु वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु वाल्मीकेर्वदनार्विन्दगलितं रामायणाख्यं मधु वाल्मीकेर्वदनार्विन्दगलितं रामायणाख्यं मधु वदनारविन्द वाल्मीकेर्वदनारविन्द
वदनारविन्द जन्म व्याधि जरा जन्म व्याधि जरा जन्म व्याधि जरा विपत्ति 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 मरणैरत्यंत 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 सोपद्रवम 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 जन्म व्याधि जरा विपत्ति मरणैरत्यंत सोपद्रवम जन्म व्याधि जरा विपत्ति मरणैरत्यंत सोपद्रवम जन्म व्याधि जरा विपत्ति मरणैरत्यंत सोपद्रवम संसारं स विहाय गच्छति अस्तु विहाय तिल विहाय संसारं स विहाय संसारं स विहाय गच्छति पुमान गच्छति पुमान गच्छति पुमान विष्णोः पदम् विष्णोः पदम् विष्णोः पदम् शाश्वतम् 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 संसारं स विहाय गच्छति पुमान् विष्णोः पदम् शाश्वता शाश्वतम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् विष्णोः पदम् विष्णोः पदं शाश्वतम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवं संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् यः कर्णाञ्जलिसम्पुटैरहरः संयक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवं संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् उत्तमं महोदय here saying it as samyak samyak it is correct only but we will be following the method of anuswara always pronounces im only okay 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 astu swagatam sujata deshmukh bagini tadupagata samasa संधियोगम सममधुरोपन तार्थ वाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दशशिरसश्च दशशिरसश्च वधम् निशामयध्वम्
निशामयध्वं निशामयध्वं तदुपगत समास संधि योगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् तदुपगत समास संधियोगं सममधुरोपनतार्थवाक्यबद्धं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् आम् उत्तमं भगिनी धन्यवादः.